ओम श्री गुरुभ्यो नमः हरि ओम गणानां त्वा गणपतिं ववामहे कविं कवीनाभमत्रवत्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणत्पदानशृण्वन्नोरभच्चेदहादनम् ओम श्री महागणपतये नमो नमः। ओम संजमे वयश्च मे प्रियञ्च मे नकावच्च मे शोभनश्च मे भद्रञ्च मे त्रयश्च मे वच्च मे सच्च मे विकच्च मे धमनञ्च मे अन्दार मे धट्टार मे दैवच्च मे रदिच्च मे विच्चञ्च मे विकच्च मे संपिच्च मे ज्ञातञ्च मे रोच्च मे पुरोच्च मे क्षीरञ्च मे लयश्च मे वसन्त मे क्वञ्च मे नामेच्च मे दीवारुच्च मे दीर्घायुष्कञ्च मे रवत्रञ्च मे अभेञ्च मे सुखञ्च मे हेनञ्च मे शोडार मे धनञ्च मे ओम शान्तिः। ओं नमः भगवते रुद्राय नमस्ते रुद्रमन्यवतो रेषवे नमः नमस्ते रुद्रमणे बाहुभ्यावृणे नमः यादयशिवदमाधवं बभूवरेतनः शिवासरव्यादारवरधानो रुद्रमृडया यादयर्तृजवाधनोरकोराभापकादिने तदा नत्तनवाहन्तमजागृहन्धाभिजागरेः याभिषङ्कृतन्दहत्ते वर्षस्तवे शिवाङ्गिरितदाङ्गुर्वाहिमुषे प्रणञ्जगद शिवेन वरधात्वा गिरिजाच्चावधावते यथा न सर्वमिथ्यकरयक्वकुण्डमनासत् अद्य वोर्भक्तापदमदेव्योऽभिषके अहेगिट्टसर्वाहं जम्पेन् सर्वाहात्यारुढान्यः रव्यत्ताम्रो अर्णवरौब्रस्वमङ्गलः ये ते मागं रुद्राभिडो रुक्कशदाः सहस्रतो वैतागुम्हेडजीमहे अरप्यामतत्पदिनीलग्रीवाभिलोकिडः उडयनं गोपा अदृहन्दधनुरहाद्य उडयनं विश्वा भूता दृष्ट्वा मृडयाजिनः अमोहत्नीलग्रीवारगत्राक्षारविरडेः अरोदेत्सदत्वा नोहन्देभ्यो करन्नमः प्रमञ्चदन्वनत्वभजोरात्म्योऽध्याम् यात्रेदवपराधः भगवप अवधत्यनुत्तमुदगत्राटहरेडसे अशेर्यहल्यानामकारिभो नः शिवना भव विद्यन्द्रकवत्निना विशल्योपानभाङ्मुदा अनेसन्नस्येरव आपुरच्चरणङ्गिरेः यातेः एतर्मेरुट्टभर्ते वभवरेदनः तयास्मान् विश्वदत्तमेक्मे अपरित्वजा नमत्ते अत्वायुदादानारदारिट्टवेः उपाभ्यावृडेर्म बाहुभ्याण्डवदन्मने परिषे जन्मनो हेतरत्वान्मुनक्य विश्वदः अतो जेडिदित्तवारे अत्पुर्निरेगिरम् नमत्ते त्वभगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालारकालाग्निरुद्राजनीलकण्ठारवृत्तिञ्जयाय सर्वेश्वराय राजवाज श्रीमन्महादेवाजरवः नमो हिरण्यभागवेदे नान्येतिशान्तपरदेरभोर्भावृक्षेभ्यः अधिकेरेभ्यः पदूनां वरदेरभोर्वः सत्यञ्जराय त्वदेवदेवतीनां वरदेरमोलमप्रजारव्याधिनेन्नानां वरदेरमोलम हरिकेदारभवेदने पुट्टानां वरदेरभोर्वभवत्सहेते जगदां वरदेरभोर्म रुद्राचारदाविने क्षेत्राणां वरदेरभोर्वः सूतादाहञ्चारुणानां वरदेरभोर्मरोगिदात्तवरदेवृक्षाणां वरदेरमोलम मन्त्रिणे वाणिजातकक्षाणां वरदेरमोलमभवन्तरेवारवत्कृताय पुरदीनां वरदेरमोर्म उच्चैर्घोरानाक्रन्देरेपक्षीणां वरदेरभोर्वकृष्णवीराय दावदेहत्वनां वरदेरमहानमत्तकमानाजिन व्याजिनः व्याजिनीनां वरदेरभोर्वकवाडङ्गिनेः तेनानां वरदेरमोलमालडङ्गिन युषजिमदेरस्कराणां वरदेरमोलमापञ्चदेवरिवञ्चदेत्तारूणां वरदेरभोर्मानि चेरवे वज्रायारण्यानां वरदेरमोलमस्रकाविभ्योरिकाघं विद्यापुटदां वरदेरभोर्माधिमद्भ्योलक्तञ्जरप्रगण्डानां वरदेरमोलमोष्णेहने गिरिद्रारकुलञ्चानां वरदेरमोलमहिमद्भ्यः तन्वाविभ्यश्च वोनमोलम आतन्वानेभ्यः प्रथितरानेभ्यश्च वोनमोलम आयश्च वोनमोलमस्यभ्यो विद्यभ्यश्च वोनमोलम आसीनेभ्यः शयानेभ्यश्च वोनमोलम सुपद्भ्यो जाग्रद्भ्यश्च वोनमोलदक्षभ्यो रावद्भ्यश्च वोनमोलम सभाभ्यः सभावरेभ्यश्च वोनमोर्वस्वेभ्योऽष्टवरेभ्यश्च वो नमः व्याजिनेभ्यो विद्दण्डेभ्यश्च वो नमः उखनाभ्यत्रिङ्गरेभ्यश्च वोर्वागृत्सेभ्यो गृत्तवरेभ्यश्च वो नमः राधेभ्यः राधवरेभ्यश्च वो नमः गणेभ्यो गर्वरेभ्यश्च वो नमः वृपेभ्यो विश्वरूपेभ्यश्च वो नमः महद्भ्याक्षुल्लकेभ्यश्च वो नमः रथिभ्यो रथेभ्यश्च वो नमः रथेभ्यो रथवरेभ्यश्च वो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमोर्दक्षोर्दकारेभ्यश्च वो नमोर्वकुलालेभ्यः कन्मारेभ्यश्च वो नमः पुञ्जिटेः वनरारेभ्यश्च वो नमः वो मृगजेभ्यः स्वनिभ्यश्च वो नमः स्वभ्यः सबलेभ्यश्च वो नमः नमो भवाय रुद्राय सर्वारपरपरये द्रमाणीलग्रीवारिघण्टाद्मकबद्धिने जव्यत्पगेदाद्वर्तकत्राट्टाहेद शतधन्वने द्रमागृहा विट्टाद्रमामिरुट्टमाय चेतपदे द्रवाः कृत्वा रवामना द्रमावृगते ठवरटिजरे द्रमावृद्धे समृद्धने द्रमाग्र्याद प्रथमा द्रमारवेदाद्राद्रवशीघ्र्याद
तेभ्यः नमोऽग्न्यादावसन्न्याः नमस्रोरत्यारडेभ्यः नमः ज्येष्ठादकलिष्टाः नमः पूर्वदारडावरदाः नमः मध्यमादावकल्पाः नमोर्गण्ठ्यादमुख्याः नमस्तोभ्याः परजज्याः नमोदाम्भ्याः दक्षेभ्याः च नमः वर्वज्यादकल्याः नमस्लोक्याः धावधान्याः नमवन्याः कक्ष्याः नमस्रवारडप्रेश्रवाय नमः आसुरेनाय चासुरथाय नमःसूराय दावण्डरे नमः ब्रह्मणे वरोधने नमः ब्रह्मणे कवचने नमः श्रुधाय रसुरेनाय नमो रुण्डुभ्याः दाहरण्याः नमो रक्तवेषप्रभुताय नमो धूतारडप्रीताय नमो रङ्गिने चेतपदे नमस्तेक्ष्णे वेदाय युधिने जन्मत्वाय युधाधन्वने वत्रुत्याय वत्याय वक्काट्याय नेभ्याय नमस्सूर्याय रस्याय नमो अनाथ्याय वदन्तावक्कोप्याय दावट्याय नमोवरड्याय दावरड्याय नमोमेघ्याय वद्युत्याय वेद्याय रप्याय नमोवाट्याय रेत्याय नमोवास्तव्याय वास्तवाय ओम नमः सोमाय रुद्राय नमस्ताम्रारडारुणाय नमस्सिंहाय नमोपदये नमो उग्राय भीमाय नमो ग्रेवराय डोरेवराय नमो इन्द्रे रगणीयते नमः वृक्षेभ्यः हरिकेशेभ्यो नमस्ताराय नमः सम्भवे नमः शङ्कराय नमस्कराय नमः शिवाय रुद्राय नमतीत्याय कुल्याय पार्याय वार्याय नमोपदरणाय श्रोत्रणाय नमः राज्याय लाट्याय वत्सत्याय वेण्याय नमोत्तिगत्याय प्रवाह्याय नमैरण्याय च प्रवत्याय नमकिङ्गलाय दक्षिणाय नमकवर्धने नमलत्याय नमोगोट्याय नगरिक्याय मत्तप्याय गेक्याय नमकाट्याय गक्वरेट्याय नमः गरित्याय वेट्याय नमपाग्द्रव्याय रस्याय नमः शुट्याय गरित्याय नमोलोप्याय दोरप्याय नमोगोट्म्याय ह्लोम्याय नमपन्याय नमन्नहत्याय नमः विघ्नरे नमः किररे प्रकिररे नमः विकिरिकेभ्यो देवानागमुदरेभ्यो नमः क्षीणकेभ्यो नमः विचन्वत्केभ्यो नमः निकटेभ्यो नमः मे वत्येभ्यः द्रापयाण्डत्पुटेरत्रण्यलोहिताम् येषां मृढानां बरुवनां भेर्मारोरेषां किञ्चनामुदे यादेर्तिरिवात्मरिवाश्वाह वेडये शिवार्द्रश्य वेडये तदानमृजीवतेः शिवाग्मुद्रारिपदे कवत्नेः क्षेद्भीराजप्रवराभे वचम् यथा न समदद्युपदे तदत्पदे विश्वम्भुट्टं ग्रामे यत्पन्नातरं नृडानोर्ध्रोतनामेष्कदक्षेद्भीराय नमदावदेवते यच्चञ्चजोच्चमुदराय देवरारश्चावदवरद्धप्रणीतो मानवहान्तवरमानोर्भगं मानवक्षण्डवरमानवक्षितम् मानवदे पितरं मोरमातरं प्रजापानतरुवो रेडः मानत्वकेतनये मान आयुष्मानो घोषमानो स्वेडिरेडः वीरान्मानोर्द्रमाविडवदे रविष्णुन्धान्वदावदे मते आरात्ते गोघ्नवरभोरग्ने शेद्भीरानुत्मेते यत्तो रक्षाचनो हरिदेव प्रोषिता नः शर्मेत्यद्विवर्गाः जगत्सुदङ्गत्तहरञ्जवानं मृगन्न भीमवत्तमुग्रं गडादिरद्धेर्द्रस्तवानो अन्यन्ते अस्तन्योपुनृसेनाः परिणोर्द्रस्य हेतुर्मुलक्कपरित्वेडस्तन्मदिरघातोः अवस्थिता भगवद्वत्तुरट्टमेट्टोकायतनिजामिडया मीरट्टवरवरवस्वो न स्वना भव परमे वृट्टायतन्निदारकित्रिमिदानाद्रिविनागम्प्रदागैः दीखिरितविलोकिनुमत्तेयत्तवगः याते रगत्रं वेटोर्नमत्तन्निवुण्डराः सहस्राणि बाहोर्तव हेरयः तासामीतानवप्राचीनामुगाग्रे सहस्राणि सहस्रधारिभूम्याहं चेतागम्डगत्रिमत्नेवसन्मान्मरे अत्यन्महत्यन्नवेहन्दरक्ये ववाधि नीलग्रीवाशगण्डाः सर्वारक्षमादराः नीलग्रीवाशगण्डारोगमुद्रावसृताः ये वृक्षसञ्जुरा नीलग्रीवावलोकिताः ये भूतानामृपदयामृकारकवर्जिनः ये अन्येडन्दिपात्रेडुरोदनानि ये पदाम्बरक्षिलबुधायव्युधः ये धीर्तानि प्रदरन्दुर्गावन्दोररङ्गिनः यथेतावन्दत्तभूरागं दत्तरथोर्द्रावरश्रे चेतागुणगत्रयोधनेवसन्मान्निमरे नमोर्त्रेभ्यो रे पृभ्यां रे अन्तरिक्षये वेढावन्नं वातो वरवरवत्तेभ्यो रथप्राचीरः दक्षिणारथपरीतिरथवरीतिरथोद्धात्तेभ्यः नमत्तेनो वडयन्तरेन्दत्माच्चनोद्भेटितं बोडम्बेरदामे त्र्यम्भं वदामहे रुगण्डिम्पट्टिवर्धनं उर्वार्गुवन्दनामुच्चोर्मुख्येर्मामदार यो रुद्रोऽग्नोरोऽप्स्योर्दीर्घोर्ध्रो विश्वाभुवनावेदत्तिरुद्राय नमोऽस्तु तमुट्टियशुरसुदन्भारावश्यसख्यैर्भेडजत्य यक्वाः महेशोः मनराज रुद्रनमोः देववसनन्दवच्च अयं मे हत्त भगवान् अयं मे भगवत्तरः अयं मे विश्ववेहेर्जोण्डङ्शिवाभिमर्दनः एते सहस्रमयीशं बाधावच्चोर्मत्यादहण्डवे तानि यज्ञस्य माहदा सर्वान् वेदामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय मृत्यवे मृत्युन्मे पाहि प्राणानाङ्ग्रन्दिरसरुद्रो महाभिषाण्डकः तेनान्नेनाप्याजस्व नमो रुद्राय मृत्यवे मृत्युन्मे पाहि ॐ शान्तिः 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 श्रीमीनाट्यं बिहारमेधरो भन्द्रेश्वरमूर्तेर्मो नमः प्रदोषकालरुद्राभिषेको शुशुभगोस्तोस्तु सुप्रतिष्ठितमस्तु ॐ शान्तिः शान्तिः शान्तिः